संवादोरात्मरवावशुभः यमाय सोमवंशं यमायुताभिः यमगुम्ह यज्ञो गच्छत्यग्नियूतो अरञ्जितः ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो तद्विष्णो परमं पदं सदा पश्यति सीतामातोष्ट संक्रामणालब्धा रक्षणंबरो देहालंकरणदष्टादः शान्यं प्रयश्चने महर्ष्याश्रम गोशाल गोसंरक्षकाय यजमानस्य वस्तं दिव्यमहं संप्रदते नमः तन्नो विष्णु प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् व्रतं सत्यं परं ब्रह्मपुरुषं सत्करम् ऊर्ध्वरेतुरूपाक्षं विश्वरूपाण्यवैनमो नमः लक्ष्मीक्षेण समुद्रराजतनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां पुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यपुत्रीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीं मोक्ष పెట్టండి ఇట్లా పెట్టేసి नक्षत्राणि वा अपामाचितनम् आयुतनवान् भवति यो नक्षत्राणि आयुतनवान् भवति यं मध्यस्य आपोमै मध्यस्य आयुतनवान् भवति य एवं वेद योपामायुतनं वेद आयुतनवान् भवति संवत्सरो वा अपामायुतनम् आयुतनं वादोवात्परवा अपश्रुतस्वाहा ओं समग्ररग्निभिस्करश्चन्नस्तवसूर्यः संवादोवात्परवा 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 अपश्रुतस्वाहा పర్వాలా పెట్టండి ఆల్రెడీ దండం పెట్టుకున్నాము